श्रीगुरुभ्यो नमः। हरिः ओम्। ओम् गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः। ओम आचम्य ओम ऋग्वेदाय स्वाहा, ओम यजुर्वेदाय स्वाहा, सामवेदाय स्वाहा। करं प्रक्षाल्य ओम विष्णोः विष्णोः विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः दक्षिणे पार्श्वे गोदावर्या शुभदक्षिणे तीरे अस्मिन् वर्तमानकालनाम व्यावहारिके चान्द्रमानेन प्रभवशिष्टा संवत्सराणां मध्ये मङ्गलकर क्रोधिनाम संवत्सरस्य उत्तरायणे पुष्यमासे कृष्णे पक्षे अद्य त्रयोदश्यायां शुभतिथौ वासरस्तु इन्दुवासरयुक्तायाम् एवं गुणगणविशेषेण विशिष्टायां पुण्यायां पुण्यकाले महापुण्यशुभतिथौ अस्य यजमानस्य गोत्रोद्भवस्य सर्वेषां सहकुटुम्बानां सहपरिवाराणां क्षेम स्थैर्य आयुष्य आरोग्याभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध पुण्य फल सिद्ध्यर्थं मनः संकल्प इष्टार्थ सिद्ध्यर्थं व्यापार व्यवहाराभिवृद्ध्यर्थं अष्टैश्वर्य प्राप्त्यर्थं मनोवांछित इष्टकाम्यार्थ फल सिद्ध्यर्थे समर्पण पूजा आराधनाख्यं कर्म करिष्येत। अस्य यजमानस्य राधा शर्मा नाम्न्याः यजमान्या मनोकामना परिपूर्णार्थं पञ्चामृतं समर्पयामि। श्रीवत्सगोत्रोद्भवस्य इळयराजगोपाल नामधेयस्य पञ्चामृतं समर्पयामि। उत्ससगोत्रोद्भवस्य प्रणव कुमार सुबोध शुक्ला नामधेयस्य पञ्चामृतं समर्पयामि। मधुपर्लगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य पञ्चामृतं समर्पयामि। अलिमान गोत्रोद्भवस्य कल्लोलदास नामधेयस्य पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य हर्षदास नामधेयस्य पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य वैभव नामधेयस्य पञ्चामृतं समर्पयामि। आत्रेयसगोत्रोद्भवस्य रेड्डी श्रीजानाम्याः पञ्चामृतं समर्पयामि। नायरगोत्रोद्भवस्य चन्द्रशेखर रामचन्द्रन नामधेयस्य पञ्चामृतं समर्पयामि। शिवगोत्रोद्भवस्य पण्डितनाथ नामधेयस्य पञ्चामृतं समर्पयामि। गौतमगोत्रोद्भवस्य अर्णव ओंकार जखाड़ी नामधेयस्य पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य आशिकचन्द्र नामधेयस्य पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य रविशंकर चौधरी नामधेयस्य पञ्चामृतं समर्पयामि। कौशलगोत्रोद्भवस्य लतिका खोस्ला नाम्याः पञ्चामृतं समर्पयामि। भारद्वाजगोत्रोद्भवस्य रत्ना मुखर्जी नाम्याः पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य प्रदीप रामचन्द्रन पिल्लै नामधेयस्य पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य विवेकानंद नायक नामधेयस्य पञ्चामृतं समर्पयामि। काश्यपगोत्रोद्भवस्य शर्मिळा नायक नाम्याः पञ्चामृतं समर्पयामि। लखुन के भट्ट गोत्रोद्भवस्य खुशबू गौतम नाम्याः पञ्चामृतं समर्पयामि। कौशिक गोत्रोद्भवस्य उमा चन्द्रशेखरन नामधेयस्य पञ्चामृतं समर्पयामि। ज्योतिषि गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः पञ्चामृतं समर्पयामि। ज्योतिषि गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः पञ्चामृतं समर्पयामि। भारद्वाज गोत्रोद्भवस्य वर्षा रमणिकलाल सोलंकी नाम्याः पञ्चामृतं समर्पयामि। काश्यप गोत्रोद्भवस्य पूर्वेश कृष्णा शेलाटकर नामधेयस्य पञ्चामृतं समर्पयामि। अलग्य गोत्रोद्भवस्य अल्ग्यागै गोत्रोद्भवस्य GDHKS नामधेयस्य पञ्चामृतं समर्पयामि। वाग्मरे गोत्रोद्भवस्य अभिषेक सोनी नामधेयस्य पञ्चामृतं समर्पयामि। श्रीवत्सगोत्रोद्भवस्य इळयराजगोपाल नामधेयस्य पुष्पमालिकां समर्पयामि। मधुपर्लगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य मानवधाप्ति नामधेयस्य पुष्पमालिकां समर्पयामि। मानवधापत्रै नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य हर्षदास नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य वैभव नामधेयस्य पुष्पमालिकां समर्पयामि। आत्रेयसगोत्रोद्भवस्य रेड्डी श्रीजानाम्याः पुष्पमालिकां समर्पयामि। नायरगोत्रोद्भवस्य चन्द्रशेखर रामचन्द्रन नामधेयस्य पुष्पमालिकां समर्पयामि। गर्गगोत्रोद्भवस्य मायां जैन नामधेयस्य पुष्पमालिकां समर्पयामि। गर्गगोत्रोद्भवस्य कृष्णन् नामधेयस्य पुष्पमालिकां समर्पयामि। आङ्गिरसगोत्रोद्भवस्य शुभं जैन नामधेयस्य पुष्पमालिकां समर्पयामि। भारद्वाजगोत्रोद्भवस्य रत्ना मुखर्जी नाम्न्याः पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य विश्वानामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य अभिषेक जयस्वाल नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य पुष्पमालिकां समर्पयामि। शिवगोत्रोद्भवस्य वडिवेलन लोकनाथन नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य स्वीटी मोण्डल नाम्न्याः पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य विवेकानंद नायक नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य शर्मिला नायक नाम्न्याः पुष्पमालिकां समर्पयामि। लखुन के भट्टगोत्रोद्भवस्य खुशबू गौतम नाम्न्याः पुष्पमालिकां समर्पयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्न्याः पुष्पमालिकां समर्पयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्न्याः पुष्पमालिकां समर्पयामि। भारद्वाजगोत्रोद्भवस्य वर्षा रमणिकलाल सोलंकी नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य पूर्वेश कृष्णा शेलाटकर नामधेयस्य पुष्पमालिकां समर्पयामि। काश्यपगोत्रोद्भवस्य विभूर्धोरा नामधेयस्य पुष्पमालिकां समर्पयामि। विश्वामित्रगोत्रोद्भवस्य गुरु कौस्तुभ नामधेयस्य पुष्पमालिकां समर्पयामि। अलग्यज्ञगोत्रोद्भवस्य GDHKS नामधेयस्य पुष्पमालिकां समर्पयामि। श्रीवत्सगोत्रोद्भवस्य इळैराजगोपाल नामधेयस्य तुलसीं समर्पयामि। तिल्लागलगोत्रोद्भवस्य प्रभाकरन् राजगोपाल नामधेयस्य तुलसीं समर्पयामि। काश्यपगोत्रोद्भवस्य शिवकुमार नामधेयस्य तुलसीं समर्पयामि। कुत्सगोत्रोद्भवस्य प्रणव कुमार सुबोध शुक्ला नामधेयस्य तुलसीं समर्पयामि। मधुपर्लगोत्रोद्भवस्य श्रीनिवास नामधेयस्य तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य वैभव नामधेयस्य तुलसीपत्रं समर्पयामि। आत्रेयसगोत्रोद्भवस्य रेड्डी श्रीजा नाम्न्याः तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य सुदेश यशवंत मेस्ता नामधेयस्य तुलसीपत्रं समर्पयामि। शाण्डिल्यगोत्रोद्भवस्य सोनल जोशी नामधेयस्य तुलसीपत्रं समर्पयामि। गर्गगोत्रोद्भवस्य अरुण गर्ग नामधेयस्य तुलसीपत्रं समर्पयामि। गर्गगोत्रोद्भवस्य अरुण गर्ग नामधेयस्य तुलसीपत्रं समर्पयामि। भागुरिगोत्रोद्भवस्य ज्योत्स्ना नारायण भिसे नामधेयस्य तुलसीपत्रं समर्पयामि। गर्गगोत्रोद्भवस्य मायांग जैन नामधेयस्य तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य शुभ्रा कुमारी नाम्न्याः तुलसीपत्रं समर्पयामि। गर्गगोत्रोद्भवस्य कृष्ण नामधेयस्य तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य रविशंकर चौधरी नामधेयस्य तुलसीपत्रं समर्पयामि। कौशलगोत्रोद्भवस्य प्रतिका कोस्ला नाम्न्याः तुलसीपत्रं समर्पयामि। भारद्वाजगोत्रोद्भवस्य रत्ना मुखर्जी नाम्न्याः तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य तुलसीपत्रं समर्पयामि। शिवगोत्रोद्भवस्य वडिवेलन लोकनाथन नामधेयस्य तुलसीपत्रं समर्पयामि। पराशरगोत्रोद्भवस्य सुशांत पाणिग्रही नामधेयस्य तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य आर्यन कश्यप नामधेयस्य तुलसीपत्रं समर्पयामि। चोप्रागोत्रोद्भवस्य राजीव कुमार नामधेयस्य तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य विवेकानंद नायक नामधेयस्य तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य शर्मिला नायक नाम्न्याः तुलसीपत्रं समर्पयामि। लखुन के भट्ट गोत्रोद्भवस्य खुशबू गौतम नाम्न्याः तुलसीपत्रं समर्पयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्न्याः तुलसीपत्रं समर्पयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्न्याः तुलसीपत्रं समर्पयामि। भारद्वाजगोत्रोद्भवस्य वर्षा रमणिकलाल सोलंकी नामधेयस्य तुलसीपत्रं समर्पयामि। काश्यपगोत्रोद्भवस्य विभूर्दोरा नामधेयस्य तुलसीपत्रं समर्पयामि। विश्वामित्रगोत्रोद्भवस्य गुरु कौस्तुभ नामधेयस्य तुलसीपत्रं समर्पयामि। अलग्यज्ञगोत्रोद्भवस्य GDHKS नामधेयस्य तुलसीपत्रं समर्पयामि। सर्वेषां मनोकामनार्थे तुलसीपत्रं समर्पयामि। श्रीवत्सगोत्रोद्भवस्य इळैराजगोपाल नामधेयस्य रक्तपुष्पं समर्पयामि। मधुपर्लगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यपगोत्रोद्भवस्य निरञ्जन सक्सेना नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यपगोत्रोद्भवस्य हर्षदास नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यपगोत्रोद्भवस्य वैभव नामधेयस्य रक्तपुष्पं समर्पयामि। आत्रेयसगोत्रोद्भवस्य रेड्डी श्रीजानाम्याः रक्तपुष्पं समर्पयामि। शिवगोत्रोद्भवस्य पण्डितनाथ नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यपगोत्रोद्भवस्य दिशा जैन नाम्याः रक्तपुष्पं समर्पयामि। शाण्डिल्यगोत्रोद्भवस्य सोनल जोशी नामधेयस्य रक्तपुष्पं समर्पयामि। साल्यऋषिगोत्रोद्भवस्य प्रतिभा सुरेश नाम्याः रक्तपुष्पं समर्पयामि। गर्गगोत्रोद्भवस्य मायांग जैन नामधेयस्य रक्तपुष्पं समर्पयामि। कात्यायन गोत्रोद्भवस्य आलोक मिश्रा नामधेयस्य रक्तपुष्पं समर्पयामि। कात्यायन गोत्रोद्भवस्य आलोक मिश्रा नामधेयस्य रक्तपुष्पं समर्पयामि। गर्गगोत्रोद्भवस्य कृष्णन नामधेयस्य रक्तपुष्पं समर्पयामि। अंग्रस गोत्रोद्भवस्य शुभम जैन नामधेयस्य रक्तपुष्पं समर्पयामि। श्रीवत्स गोत्रोद्भवस्य सुमित्रा नाम्याः रक्तपुष्पं समर्पयामि। भारद्वाज गोत्रोद्भवस्य रत्ना मुखर्जी नाम्याः रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य विश्वा नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य प्रदीप रामचंद्रन पिल्लै नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य स्वीटी मोण्डल नाम्याः रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य विवेकानंद नायक नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य शर्मिला नायक नाम्याः रक्तपुष्पं समर्पयामि। लखुन के भट्ट गोत्रोद्भवस्य खुशबू गौतम नाम्याः रक्तपुष्पं समर्पयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः रक्तपुष्पं समर्पयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः रक्तपुष्पं समर्पयामि। भारद्वाज गोत्रोद्भवस्य वर्षा रमणिकलाल सोलंकी नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य पूर्वेश कृष्णा शेलाटकर नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य समीर विनोद राय भयानी नामधेयस्य रक्तपुष्पं समर्पयामि। हरितस गोत्रोद्भवस्य कौशल नाम्याः रक्तपुष्पं समर्पयामि। राजीव कुमार भगवत प्रसाद जोशी नामधेयस्य रक्तपुष्पं समर्पयामि। काश्यप गोत्रोद्भवस्य प्रीतिराज नामधेयस्य रक्तपुष्पं समर्पयामि। मिथुन मौर्य नामधेयस्य रक्तपुष्पं समर्पयामि। नीलकण्ठन केयम नामधेयस्य रक्तपुष्पं समर्पयामि। मौमिता नाम्याः रक्तपुष्पं समर्पयामि। बच्छस्य गोत्रोद्भवस्य शीतल त्रिपाठी नाम्याः रक्तपुष्पं समर्पयामि। भृगु गोत्रोद्भवस्य त्रिभुवन प्रताप सिंह नामधेयस्य रक्तपुष्पं समर्पयामि। विश्वामित्र गोत्रोद्भवस्य गुरु कौस्तभ नामधेयस्य रक्तपुष्पं समर्पयामि। अमृता राज नामधेयस्य अमृता राज नाम्याः रक्तपुष्पं समर्पयामि। मनीष नामधेयस्य रक्तपुष्पं समर्पयामि। अलग्य गोत्रोद्भवस्य GDHKS नामधेयस्य रक्तपुष्पं समर्पयामि। रामू कुशवा नामधेयस्य रक्तपुष्पं समर्पयामि। उमेश शर्मा नामधेयस्य रक्तपुष्पं समर्पयामि। जगदीश कुमार नामधेयस्य रक्तपुष्पं समर्पयामि। जगदीश कुमार नामधेयस्य रक्तपुष्पं समर्पयामि। हीरा सिंह नेगी नामधेयस्य रक्तपुष्पं समर्पयामि। उत्कर्ष मिश्रा नामधेयस्य रक्तपुष्पं समर्पयामि। धीराजी नामधेयस्य रक्तपुष्पं समर्पयामि। लक्ष्मण सिंह नामधेयस्य रक्तपुष्पं समर्पयामि। संजय कुमार जोंग नामधेयस्य रक्तपुष्पं समर्पयामि। सर्वेषां मनोकामनार्थे रक्तपुष्पं समर्पयामि। श्रीवत्स गोत्रोद्भवस्य इळै राजगोपाल नामधेयस्य रक्तचन्दनं समर्पयामि। मधुपर्ल गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य रक्तचन्दनं समर्पयामि। काश्यप गोत्रोद्भवस्य वैभव नामधेयस्य रक्तचन्दनं समर्पयामि। आत्रेयस गोत्रोद्भवस्य रेड्डी श्रीजानाम्याः रक्तचन्दनं समर्पयामि। गर्ग गोत्रोद्भवस्य मायांग जैन नामधेयस्य रक्तचन्दनं समर्पयामि। भारद्वाज गोत्रोद्भवस्य रत्ना मुखर्जी नाम्याः रक्तचन्दनं समर्पयामि। काश्यप गोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य रक्तचन्दनं समर्पयामि। काश्यप गोत्रोद्भवस्य विवेकानंद नायक नामधेयस्य रक्तचन्दनं समर्पयामि। काश्यप गोत्रोद्भवस्य शर्मिला नायक नाम्याः रक्तचन्दनं समर्पयामि। ज्योतिष गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः रक्तचन्दनं समर्पयामि। ज्योतिष गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः रक्तचन्दनं समर्पयामि। काश्यप गोत्रोद्भवस्य पूर्वेश कृष्णा शेलाटकर नामधेयस्य रक्तचन्दनं समर्पयामि। काश्यप गोत्रोद्भवस्य विभोर दोरा नामधेयस्य रक्तचन्दनं समर्पयामि। अलग्य गोत्रोद्भवस्य GDHKS नामधेयस्य रक्तचन्दनं समर्पयामि। श्रीवत्स गोत्रोद्भवस्य इळै राजगोपाल नामधेयस्य पंचमेवं समर्पयामि। मधुपर्ल गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य पंचमेवं समर्पयामि। काश्यप गोत्रोद्भवस्य हर्षदास नामधेयस्य पंचमेवं समर्पयामि। काश्यप गोत्रोद्भवस्य वैभव नामधेयस्य पंचमेवं समर्पयामि। आत्रेयस गोत्रोद्भवस्य रेड्डी श्रीजा नाम्न्याः पञ्चमेवं समर्पयामि। शाण्डिल्य गोत्रोद्भवस्य सोनल जोशी नामधेयस्य पञ्चमेवं समर्पयामि। वत्स गोत्रोद्भवस्य आकांक्ष तोमर सिंह नामधेयस्य पञ्चमेवं समर्पयामि। गर्ग गोत्रोद्भवस्य अरुण गर्ग नामधेयस्य पञ्चमेवं समर्पयामि। गर्ग गोत्रोद्भवस्य अरुण गर्ग नामधेयस्य पञ्चमेवं समर्पयामि। कौण्डिन्यस्य गोत्रोद्भवस्य वेदाल श्रीनिवास नामधेयस्य पञ्चमेवं समर्पयामि। साल्य ऋषि गोत्रोद्भवस्य प्रतिभा सुरेश नाम्न्याः पञ्चमेवं समर्पयामि। गर्ग गोत्रोद्भवस्य मायांक जैन नामधेयस्य पञ्चमेवं समर्पयामि। कौशल गोत्रोद्भवस्य रितिका कोस्ता नाम्न्याः पञ्चमेवं समर्पयामि। भारद्वाज गोत्रोद्भवस्य रत्ना मुखर्जी नाम्न्याः पञ्चमेवं समर्पयामि। काश्यप गोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य पञ्चमेवं समर्पयामि। शिव गोत्रोद्भवस्य वडिवेलन लोकनाथन नामधेयस्य पञ्चमेवं समर्पयामि। चोप्रा गोत्रोद्भवस्य काश्यप गोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य पञ्चमेवं समर्पयामि। शिव गोत्रोद्भवस्य वडिवेलन लोकनाथन नामधेयस्य पञ्चमेवं समर्पयामि। चोप्रा गोत्रोद्भवस्य राजीव कुमार नामधेयस्य पञ्चमेवं समर्पयामि। ज्योतिष गोत्रोद्भवस्य शशिप्रभा गौतम नाम्न्याः पञ्चमेवं समर्पयामि। ज्योतिष गोत्रोद्भवस्य शशिप्रभा गौतम नामधेयस्य पञ्चमेवं समर्पयामि। विश्वामित्र गोत्रोद्भवस्य प्रवीण कलाल नामधेयस्य पञ्चमेवं समर्पयामि। काश्यप गोत्रोद्भवस्य विभूर दोरा नामधेयस्य पञ्चमेवं समर्पयामि। अलग्य गोत्रोद्भवस्य GDHKS नामधेयस्य पञ्चमेवं समर्पयामि। सर्वेषां मनोकामनार्थे पञ्चमेवं समर्पयामि। सागर गोत्रोद्भवस्य सचिन कुमार नामधेयस्य तन्तुं समर्पयामि। श्रीवत्स गोत्रोद्भवस्य इळयराजगोपाल नामधेयस्य तन्तुं समर्पयामि। इलागल गोत्रोद्भवस्य प्रभाकरन राजगोपाल नामधेयस्य पञ्चमे तन्तुं समर्पयामि। मधुपर्ल गोत्रोद्भवस्य श्रीनिवास राव नामधेयस्य तन्तुं समर्पयामि। विष्णु गोत्रोद्भवस्य नितिन नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य निरंजन सक्सेना नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य हर्षदास नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य वैभव नामधेयस्य तन्तुं समर्पयामि। आत्रेयस गोत्रोद्भवस्य रेड्डी श्रीजा नाम्न्याः तन्तुं समर्पयामि। नायर गोत्रोद्भवस्य चंद्रशेखर रामचंद्रन नामधेयस्य तन्तुं समर्पयामि। शिव गोत्रोद्भवस्य पंडित नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य योगेश सलूजा नामधेयस्य तन्तुं समर्पयामि। शाण्डिल्य गोत्रोद्भवस्य सोनल जोशी नामधेयस्य तन्तुं समर्पयामि। गर्ग गोत्रोद्भवस्य अरुण गर्ग नामधेयस्य तन्तुं समर्पयामि। सिन्धुवान गोत्रोद्भवस्य विनायक गांधी नामधेयस्य तन्तुं समर्पयामि। चंद्रायन गोत्रोद्भवस्य शरत आलोक पांडे नामधेयस्य तन्तुं समर्पयामि। कौंडिन्य गोत्रोद्भवस्य लीला बहुदूर खात्री नाम्न्याः तन्तुं समर्पयामि। गर्ग गोत्रोद्भवस्य अरुण गर्ग नामधेयस्य तन्तुं समर्पयामि। साल्य ऋषि गोत्रोद्भवस्य प्रतिभा सुरेश नाम्न्याः तन्तुं समर्पयामि। भागुरी गोत्रोद्भवस्य ज्योत्स्ना नारायण बिसे नाम्न्याः तन्तुं समर्पयामि। गर्ग गोत्रोद्भवस्य मायांक जैन नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य सुनील विश्वास नामधेयस्य तन्तुं समर्पयामि। पैडिपाल गोत्रोद्भवस्य रविचंद्रन सुजाता नाम्या तन्तुं समर्पयामि। चावानयमारुषि गोत्रोद्भवस्य गालीपेल्ली लोकनाथ नामधेयस्य तन्तुं समर्पयामि। कौशल गोत्रोद्भवस्य अर्चिका घोस्ता नाम्या तन्तुं समर्पयामि। भारद्वाज गोत्रोद्भवस्य रत्ना मुखर्जी नाम्या तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य ज्योतिकर पांड्या नाम्न्याः तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य विश्वा नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य अभिषेक जयस्वाल नामधेयस्य तन्तुं समर्पयामि। वल्लुट्ल गोत्रोद्भवस्य रंगमन्नार नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य तन्तुं समर्पयामि। भारद्वाज गोत्रोद्भवस्य सीमा दार्दुबे नाम्न्याः तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य प्रदीप रामचंद्रन पिल्लै नामधेयस्य तन्तुं समर्पयामि। चंद्रायन गोत्रोद्भवस्य शरत आलोक पांडे नामधेयस्य तन्तुं समर्पयामि। शिव गोत्रोद्भवस्य वडिवेलन लोकनाथन नामधेयस्य तन्तुं समर्पयामि। मधुकुल्य गोत्रोद्भवस्य लिपिका बारल नाम्न्याः तन्तुं समर्पयामि। वत्स भारद्वाज गोत्रोद्भवस्य नीतू नाम्न्याः तन्तुं समर्पयामि। पैडिपाल गोत्रोद्भवस्य शिरीषा नवीक्षा जैनेश नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य विवेकानंद नायक नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य शर्मिला नायक नाम्न्याः तन्तुं समर्पयामि। पंकज नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य शुभांगी राजाराम गरडे नामधेयस्य तन्तुं समर्पयामि। लखुन के भट्ट गोत्रोद्भवस्य खुशबू गौतम नाम्न्याः तन्तुं समर्पयामि। कौशिक गोत्रोद्भवस्य उमा चंद्रशेखर नामधेयस्य तन्तुं समर्पयामि। ज्योतिषिगोत्रोद्भवस्य शशिप्रभा गौतम नाम्न्या तन्तुं समर्पयामि। ज्योतिषगोत्रोद्भवस्य शशिप्रभा गौतम नाम्न्या तन्तुं समर्पयामि। भारद्वाजगोत्रोद्भवस्य वर्षा रमणिकलाल सोलंकी नाम्न्या तन्तुं समर्पयामि। श्रीवत्स गोत्रोद्भवस्य जे श्रीनिवास नामधेयस्य तन्तुं समर्पयामि। यूके गोत्रोद्भवस्य हरिचंदन दास नामधेयस्य तन्तुं समर्पयामि। काश्यप गोत्रोद्भवस्य पूर्वेश कृष्णा शेलाटकर नामधेयस्य तन्तुं समर्पयामि। भारद्वाज गोत्रोद्भवस्य देवांजन देव नामधेयस्य तन्तुं समर्पयामि। सुरेश परमार नामधेयस्य तन्तुं समर्पयामि। सरोज कुशवाहा नामधेयस्य तन्तुं समर्पयामि। सुगंध तिवारी नामधेयस्य तन्तुं समर्पयामि। नितेश के पांडव नामधेयस्य तन्तुं समर्पयामि। विश्वामित्र गोत्रोद्भवस्य प्रवीण कालाल नामधेयस्य तन्तुं समर्पयामि। संजय नामधेयस्य तन्तुं समर्पयामि। आकाश लोधी नामधेयस्य तन्तुं समर्पयामि। जगेश्वर नामधेयस्य तन्तुं समर्पयामि। शंकर कोम्पेली नामधेयस्य तन्तुं समर्पयामि। काश्यपगोत्रोद्भवस्य विभूर डोरा नामधेयस्य तन्तुं समर्पयामि। धर्मेंद्र उर्फ राजा गोविंद राव पाटिल नामधेयस्य तन्तुं समर्पयामि। संतोष कुमार दुबे नामधेयस्य तन्तुं समर्पयामि। अनिल कुमार नामधेयस्य तन्तुं समर्पयामि। प्रशांत कुमार शर्मा नामधेयस्य तन्तुं समर्पयामि। संतोष कुमार शुक्लम नामधेयस्य तन्तुं समर्पयामि। भारद्वाज इंडोरिया गोत्रोद्भवस्य नारायण नामधेयस्य तन्तुं समर्पयामि। अमितावा गोरै नाम्याः तन्तुं समर्पयामि। विश्वामित्र गोत्रोद्भवस्य गुरु कौस्तुभ नामधेयस्य तन्तुं समर्पयामि। चुम्मन लाल वर्मा नामधेयस्य तन्तुं समर्पयामि। अजय नामधेयस्य तन्तुं समर्पयामि। काश्यपगोत्रोद्भवस्य जेनिल डुमास्या नामधेयस्य तन्तुं समर्पयामि। अलग्य गोत्रोद्भवस्य GDHKS नामधेयस्य तन्तुं समर्पयामि। अशोक कुमार नामधेयस्य तन्तुं समर्पयामि। धनंजया गोत्रोद्भवस्य अप्पलराजु नामधेयस्य तन्तुं समर्पयामि। अजय कुमार कुशवाहा नामधेयस्य तन्तुं समर्पयामि। शिवम नामधेयस्य तन्तुं समर्पयामि। मंडेका गोत्रोद्भवस्य दीपक गुप्ता नामधेयस्य तन्तुं समर्पयामि। चित्ररथ गोत्रोद्भवस्य नेहा नाम्या तन्तुं समर्पयामि। दशरथ सिंह कुर्मी नामधेयस्य तन्तुं समर्पयामि। सर्वेषां मनोकामनार्थे तन्तु समर्पणं समर्पयामि। अखंड दीप दर्शनं च करिष्येत। रेणुका गोत्रोद्भवस्य गिरिजाम्बिके नाम्याः अखंड दीपं दर्शयामि। राधा शर्मा नाम्याः अखंड दीपं दर्शयामि। श्रीवत्स गोत्रोद्भवस्य इळे राजगोपाल नामधेयस्य अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य शिवकुमार नामधेयस्य अखंड दीपं दर्शयामि। मधुपर्ल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य मानव धापत्रे नामधेयस्य अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य हर्षदास नामधेयस्य अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य वैभव नामधेयस्य 21 अखंड दीपं दर्शयामि। नायर गोत्रोद्भवस्य चंद्रशेखर रामचंद्र नामधेयस्य अखंड दीपं दर्शयामि। शिव गोत्रोद्भवस्य पंडितनाथ नामधेयस्य अखंड दीपं दर्शयामि। शांडिल्य गोत्रोद्भवस्य सोनल जोशी नामधेयस्य अखंड दीपं दर्शयामि। गर्ग गोत्रोद्भवस्य अरुण गर्ग नामधेयस्य अखंड दीपं दर्शयामि। सिद्वान गोत्रोद्भवस्य विनायक गांधी नामधेयस्य अखंड दीपं दर्शयामि। गर्ग गोत्रोद्भवस्य अरुण गर्ग नामधेयस्य अखंड दीपं दर्शयामि। साल्यर्षि गोत्रोद्भवस्य प्रतिभा सुरेश नाम्या अखंड दीपं दर्शयामि। भागुरी गोत्रोद्भवस्य ज्योत्स्ना नारायण विसे नाम्या अखंड दीपं दर्शयामि। शिव गोत्रोद्भवस्य चैत्रा नाम्या अखंड दीपं दर्शयामि। गर्ग गोत्रोद्भवस्य मायांग जैन नामधेयस्य अखंड दीपं दर्शयामि। विश्वामित्र गोत्रोद्भवस्य अनुराधा मित्रा नाम्या अखंड दीपं दर्शयामि। शांडिल्य गोत्रोद्भवस्य देवनील पाठक नामधेयस्य अखंड दीपं दर्शयामि। गर्ग गोत्रोद्भवस्य कृष्णन नामधेयस्य अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य रविशंकर चौधरी नामधेयस्य अखंड दीपं दर्शयामि। श्रीवत्स गोत्रोद्भवस्य सुमित्रा नाम्या अखंड दीपं दर्शयामि। कौशल गोत्रोद्भवस्य रितिका खोसला नाम्याः अखंड दीपं दर्शयामि। काश्यमवन गोत्रोद्भवस्य रामदेव खंडेडिया नामधेयस्य अखंड दीपं दर्शयामि। भारद्वाज गोत्रोद्भवस्य रत्ना मुखर्जी नाम्याः अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य ज्योतिकर पांड्या नाम अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य विश्वानामधेयस्य अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य अभिषेक जयस्वाल नामधेयस्य अखंड दीपं दर्शयामि। काश्यप गोत्रोद्भवस्य रोहित दीपक मध्याह्न नामधेयस्य अखंड दीपं दर्शयामि। भारद्वाज गोत्रोद्भवस्य सीमाधार दुबे नाम्याः अखंड दीपं दर्शयामि। शिव गोत्रोद्भवस्य वडिवेलन लोकनाथन नामधेयस्य अखंड दीपं दर्शयामि। मधुकुल्य गोत्रोद्भवस्य लिपिका बारल नाम्याः अखण्डदीपं दर्शयामि। काश्यप गोत्रोद्भवस्य राधा शर्मा नाम्याः अखण्डदीपं दर्शयामि। पैडिपाल गोत्रोद्भवस्य शिरीषा नवीषा जैनेश नामधेयस्य अखण्डदीपं दर्शयामि। काश्यप गोत्रोद्भवस्य विवेकानन्द नायक नामधेयस्य अखण्डदीपं दर्शयामि। मधुकुल्य गोत्रोद्भवस्य लिपिका बारल नाम्याः 11 अखण्डदीपं दर्शयामि। काश्यप गोत्रोद्भवस्य शर्मिळा नायक नाम्याः अखण्डदीपं दर्शयामि। विष्णुगोत्रोद्भवस्य कृष्णमूर्ति नामधेयस्य अखण्डदीपं दर्शयामि। लखुन के भट्ट गोत्रोद्भवस्य खुशबू गौतम नाम्याः अखण्डदीपं दर्शयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः 11 दीपं दर्शयामि। ज्योतिषी गोत्रोद्भवस्य शशिप्रभा गौतम नाम्याः 11 अखण्डदीपं दर्शयामि। भारद्वाज गोत्रोद्भवस्य वर्षा रमणिकलाल सोलंकी नाम्याः अखण्डदीपं दर्शयामि। श्रीवत्स गोत्रोद्भवस्य जय श्रीनिवासन नामधेयस्य अखण्डदीपं दर्शयामि। वल्लुट्ल गोत्रोद्भवस्य रंगमन्नार नामधेयस्य अखण्डदीपं दर्शयामि। सहस्रनान गोत्रोद्भवस्य प्रिया नाम्याः अखण्डदीपं दर्शयामि। सहस्रनान गोत्रोद्भवस्य प्रिया नाम्याः अखण्डदीपं दर्शयामि। सहस्रनान गोत्रोद्भवस्य मोहित वर्मा नामधेयस्य अखण्डदीपं दर्शयामि। सहस्रनान गोत्रोद्भवस्य धैर्यावर्मा नाम्याः अखण्डदीपं दर्शयामि। सहस्रनान गोत्रोद्भवस्य धृतिवर्मा नाम्याः अखण्डदीपं दर्शयामि। काश्यप गोत्रोद्भवस्य अभिषेक कुमार नामधेयस्य अखण्डदीपं दर्शयामि। काश्यप गोत्रोद्भवस्य उमांग वर्मा नामधेयस्य अखण्डदीपं दर्शयामि। काश्यप गोत्रोद्भवस्य पूर्वेश कृष्ण शेलाटकर नामधेयस्य अखण्डदीपं दर्शयामि। विश्वामित्र गोत्रोद्भवस्य प्रवीण कलाल नामधेयस्य अखण्डदीपं दर्शयामि। काश्यप गोत्रोद्भवस्य विभूर दोरा नामधेयस्य अखण्डदीपं दर्शयामि। अलग्य गोत्रोद्भवस्य GDHKS नामधेयस्य अखण्डदीपं दर्शयामि। सर्वेषां मनोकामनार्थे अखण्डदीपदर्शनं समर्पयामि। ॐ ध्रुवं ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं सोमो वा एतस्य राज्यमादत्ते यो राजा सम्राज्यो वा सोमेन यजते। दिव्यनीराजनदीपं दर्शयामि रक्षां धारयामि। जय इंदिरारमण गोविंदा लक्ष्मी नरसिंह पादारविंद गोविंदा गोविंदा।